అందరికీ నమస్కారం ద్వాదశనామ స్తోత్రం మహామహిమాన్వితమైన స్తోత్రం ఇది ప్రథమం శ్రీధర విద్యా ద్వితీయం రఘునాయకం తృతీయం రామచంద్ర చతుర్థం రావణాంతకం पञ्चमं लोकपूज्यं च षष्टमं जानकीपतिं सप्तमं वासुदेवं च श्रीरामं चाष्टमं तथा नवमं जलदस्यामं दशमं लक्ष्मणाग्रजम् एकादशं च गोविन्दं द्वादशं सेतुबन्धनं द्वादशैतानि नामानि यः पटे श्रद्धयान्वितः अर्धरात्रे तु द्वादस्यां कुष्ठदारिद्र्यनाशनम् अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणं ब्रह्महत्यासुरापानं गोहत्यादिनिवारणम् सप्तवारं पठे नित्यं सर्वारिष्टनिवारणं ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः अश्वमेधशतं पुण्यं ब्रह्मलोकं गमिष्यति इति श्रीस्कान्दपुराणे उत्तरखण्डे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रम्